दशमस्कन्धः अथ षड्विंशोऽध्यायः 26th chapter. श्रीशुक उवाच एवं विधानि कर्माणि गोपाकृष्णस्य वीक्ष्यते तद्वीर्यविदः प्रोचुः समभ्येत्य सुविस्मिताः श्रीशुक उवाच एवं विधानि कर्माणि गोपाकृष्णस्य वीक्ष्यते अतद्वीर्यविदः प्रोचुः समभ्येत्य सुविस्मिताः बालकस्य यदेतानि कर्माणि अत्यद्भुतानि वै कथमर्हत्य सौजन्म रामेषु आत्मजुगुप्सितम् बालकस्य यदेतानि कर्माणि अत्यद्भुतानि वै कथमर्हत्य सौजन्म रामेषु आत्मजुगुप्सितम् यः सप्ताहायनो बालः करेणैकेन लीलया कथं बिभ्रद्गिरिवरम् पुष्करं गजराडिव यः सप्ताहायनो बालः करेणैकेन लीलया कथं बिभ्रद्गिरिवरम् पुष्करं गजराडिव लोकेनामीलिताक्षेण पूतनाया महूजसः नीतस्तनः सह प्राणैः कालेनेव वयस्तनोः इन्वतो अदशयानस्य हास्यस्य चरणा उदक अनो अपतद्विपर्यस्तम् उदतः प्रपदाहतम् एकहायन आसीनः क्रियमाणो विहायसा दैत्येन यस्त्रिणावर्तम् दैत्येन यस्तृणावर्तम्
अहङ्कण्ठग्रहातुरम् कण्ठग्रहातुरम् अहं कण्ठग्रहातुरम् एकहायनासीनः क्रियमाणो विहाय सा दैत्येन यस्तृणावर्तम् अहं कण्ठग्रहातुरम् क्वचिद्धय्यङ्गवस्तैन्ये क्वचिद्धय्यङ्गवस्तैः मात्राबद्ध उलूकले गच्छन् अर्जुनयोर्मध्ये बाहुभ्यां तावपातयत् वने सञ्चारयन् वत्सान् रामो बालकैर्वृतः हन्तु कामं बकं दोर्भ्याम् ततो हरिम् अपाटयत् सञ्चारयन् वत्सान् स रामो बालकैर्वृतः हन्तुकामं बकं दोर्भ्याम् मुखतो हरिम् अपाटयत् वत्सेषु वत्सरूपेण वत्सेषु प्रविशन्तं जिघांसया प्रविशन्तं जिघांसया अध्वान्यपातयत्तेन हत्वान्यपातयत्तेन कपित्तानि च लीलया वत्सरूपेण प्रविशन्तं जिघांसया हत्वान्यपातयत्तेन कपित्थानि च लीलया मत्वा रासभदैस्तेयम् हत्वा रासभदैतेयम् तद्बन्धूंश्च बलान्वितः चक्रे तालवनं क्षेमम् परिपक्वफलान्वितम् परिपक्वफलान्वितम् तद्वारासभदैतेयम् तद्बन्धोश्च बलान्वितः चक्रे तालवनं क्षेमम् परिपक्वफलान्वितम् प्रलम्बं धातयित्वोग्रम् बलेन बलशालिना अमोचयद्व्रजपशून् गोपांशरण्यवन्नितः ब्रह्मं धातयित्वाग्रं बलेन बलशालिना अमोचयद्व्रजपशून् गोपांशरण्यवन्नितः आशीविशतमाहीन्द्रम्
दमित्वा विमदं ह्रदात् दमित्वा विमदं ह्रदात् दमित्वा विमदं ह्रदात् प्रसह्य उद्वास्य यमुनाम् प्रसह्य उद्वास्य यमुनां प्रसह्य उद्वास्य यमुनां चक्रेऽसौ निर्विशोदकाम् चक्रेशो निर्विशोदकाम् चक्रेशो निर्विशोदकाम् काशीविशदमाहीन्द्रम् दमित्वा विमदं ह्रदात् प्रसह्य उद्वास्य यमुनां चक्रेशो निर्विशोदकाम् त्यजस्त अनुरागोऽस्मिन् त्यजश्च अनुरागोऽस्मिन् दुस्त्यजश्च अनुरागोऽस्मिन् सर्वेषां नो व्रजौकसाम् सर्वेषां नो व्रजौकसाम् सर्वेषां नो व्रजौकसाम् नन्दते तनये अस्मासु नन्दते तनये अस्मासु नन्दते तनये अस्मासु तस्याप्यौत्पत्तिकः कथम् तस्याप्योत्पत्तिकः कथम् तस्याप्योत्पत्तिकः कथम् दुश्चदश्चानुरागोऽस्मिन् सर्वेषां नो व्रजौकसाम् नन्दते तनये अस्मासु तस्याप्योत्पत्तिकः कथम् स्वसप्तहायनो बालः सप्तहायनो बालः सप्तहायनो बालः स्वमहाद्रिविधारणम् महाद्रिविधारणम् त्वमहाद्रिविधारणम् ततो नो जायते शङ्का ततो नो जायते शङ्का ततो नो जायते शङ्का जनाथा तवात्मजे प्रजनाथातवात्मजे प्रजनाथातवात्मजे वसप्तहायनो बालः त्वमहद्विधारणम् ततो नो जायते शङ्का प्रजनाथातवात्मजे श्रीहरये नमः हरये